नारायण अखिल गुरो भगवन्नमस्ते। नमस्ते। दशकं 5 विराट पुरुष उत्पत्तिः। व्यक्ता व्यक्तमिदं व्यक्ता व्यक्तमिदं न किञ्चिदभवत् न किञ्चिदभवत् प्राक्प्राकृतप्रक्षये प्राक्प्राकृतप्रक्षये व्यक्ता व्यक्तमिदं व्यक्ता व्यक्तमिदं न किञ्चिदभवत् न किञ्चिदभवत् प्राक्प्राकृतप्रक्षये प्राक्प्राकृतप्रक्षये मायायां गुणसाम्यरुद्धविकृतो मायायां गुणसाम्यरुद्धविकृतौ त्वय्यागतायां लयम् त्वय्यागदायां लयम् मायायां गुणसाम्यरुद्धविकृतो मायायां गुणसाम्यरुद्धविकृतौ त्वय्यागतायां लयम् त्वय्यागतायां लयम् नो मृत्युश्च तदामृतं च समभून् नो मृत्युश्च तदामृतं च समभून् आह्नो न रात्रे स्थितिः आह्नो न रात्रे स्थितिः नो मृत्युश्च तदामृतं च समभून् नो मृत्युश्च तदामृतं च समभून् आह्नो न रात्रे स्थितिः आह्नो न रात्रे स्थितिः तत्रैकस्त्वमशिष्यथा किल परा तत्रैकस्त्वमशिष्यता किल परा नन्दप्रकाशात्मना नन्दप्रकाशात्मना तत्रैकस्त्वमशिष्यथा किल परा तत्रैकस्त्वमशिष्यता किल परा नन्दप्रकाशात्मना नन्दप्रकाशात्मना व्यक्ता व्यक्तमिदं न किञ्चिदभवत् प्राक्प्राकृतप्रक्षये व्यक्ता व्यक्तमिदं न किञ्चिदभवत् प्राक्प्राकृतप्रक्षये मायायां गुणसाम्यरुद्धविकृतौ त्वय्यागतायां लयम् मायायां गुणसाम्यरुद्धविकृतौ त्वय्यागदायां लयम् नो मृत्युश्च तदामृतं च समभून् आह्नो न रात्रे स्थितिः नो मृत्युश्च तदामृतं च समभून् आह्नो न रात्रे स्थितिः तत्रैकस्त्वमशिष्यथा किल परा नन्दप्रकाशात्मना तत्रैकस्त्वमशिष्यता किल परा नन्दप्रकाशात्मना व्यक्ता व्यक्तमिदं न किञ्चिदभवत् प्राक्प्राकृतप्रक्षये मायायां गुणसाम्यरुद्धविकृतौ त्वय्यागतायां लयम् नो मृत्युश्च तदामृतं च समभून् आह्नो न रात्रे स्थितिः तत्रैकस्त्वमशिष्यथा किल परा नन्दप्रकाशात्मना कालः कर्मगुणाश्च जीवनिवः कालः कर्मगुणाश्च जीवनिवः विश्वं च कार्यं विभो
विश्वं च कार्यं विभो कालः कर्मगुणाश्च जीवनिवः कालः कर्मगुणाश्च जीवनिवः विश्वं च कार्यं विभो विश्वं च कार्यं विभो चिल्लीलारतिमेयुषि त्वयि तदा चिल्लीलारदिमेयुषि त्वयि तदा आ निर्लीनतामाययुः निर्लीनदामाययुः चिल्लीलारतिमेयुषि त्वयि तदा चिल्लीलारदिमेयुषि त्वयि तदा निर्लीनतामाययुः निर्लीनतामाययुः तेषां नैव वदन्त्यसत्यमयि भोः तेषां नैव वदन्त्य तस्य मयि भो शक्त्यात्मना तिष्ठताम् शक्त्यात्मना तिष्ठताम् तेषां नैव वदन्त्यसत्त्वमयि भोः तेषां नैव वदन्त्य सत्त्वमयि भो शक्त्यात्मना तिष्ठताम् शक्त्यात्मना तिष्ठताम् नो चेत् किं गगनप्रसूनसदृशाम् नो चेत् किं गगनप्रसूनसदृशाम् भूयो भवेत् सम्भवः भूयो भवेत् सम्भवः नो चेत् किं गगनप्रसूनसदृशाम् नो चेत् किं गगनप्रसूनसदृशाम् भूयो भवेत् सम्भवः भूयो भवेत् सम्भवः कालः कर्मगुणाश्च जीवनिवः विश्वं च कार्यं विभो कालः कर्म गुणाश्च जीवनिवः विश्वं च कार्यं विभो चिल्लीलारतिमेयुषि त्वयि तदा निर्लीनतामाययुः चिल्लीलारदिमेयुषि त्वयि तदा निर्लीनदामाययुः तेषां नैव वदन्त्यसत्त्वमयि भोः शक्त्यात्मना तिष्ठताम् तेषां नैव सत्त्वमयि भो शक्त्यात्मना तिष्ठताम् नो चेत् किं गगनप्रसूनसदृशाम् भूयो भवेत् सम्भवः नो चेत् किं गगनप्रसूनसदृशाम् भूयो भवेत् सम्भवः कालः कर्मगुणाश्च जीवनिवः विश्वं च कार्यं विभो चिल्लीलारतिमेयुषि त्वयि तदा निर्लीनतामाययुः तेषां नैव वदन्त्यसत्त्वमयि भो शक्त्यात्मना तिष्ठताम् नो चेत् किं गगनप्रसूनसदृशाम् भूयो भवेत् सम्भवः एवं च द्विपरार्धकालविगता एवं च द्विपरार्धकालविगता वीक्षांसि सृक्षात्मिकाम् वीक्षां शुश्रूषात्मिकाम् एवं च द्विपरार्धकालविगता एवं च द्विपरार्धकालविगता वीक्षांसि सृक्षात्मिकाम् वीक्षां शुश्रूषात्मिकाम्
बिभ्राणे त्वयि चुक्षुभे त्रिभुवनी विप्राणे त्वयि चक्षुभे त्रिभुवनी भावाय माया स्वयं भावाय माया स्वयं बिभ्राणे त्वयि चुक्षुभे त्रिभुवनी विप्राणे त्वयि चक्षुभे त्रिभुवनी भावाय माया स्वयं भावाय माया स्वयं मायातः खलु कालशक्तिरखिला मायातः खलु कालशक्तिरखिला दृष्टं स्वभावोऽपि च दृष्टं स्वभावोऽपि च मायातः खलु कालशक्तिरखिला मायातः खलु कालशक्तिरखिला दृष्टं स्वभावोऽपि च दृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विदधुः प्रादुर्भूय गुणान् विकास्य विदतुः तस्या सहायक्रिया तस्या सहायक्रियाम् प्रादुर्भूय गुणान् विकास्य विदधुः प्रादुर्भूय गुणान् विकास्य विदतुः तस्या सहायक्रिया तस्या सहायक्रियाम् एवञ्च द्विपरार्धकालविगता वीक्षांसि सृक्षात्मिका एवं च द्विपरार्थकालविगता वीक्षां सुषुक्षात्मिकाम् बिभ्राणे त्वयि चुक्षुभे त्रिभुवनी भावाय माया स्वयं विप्राणे त्वयि चुक्षुभे त्रिभुवनी भावाय माया स्वयं मायातः खलु कालशक्तिरखिला दृष्टं स्वभावोऽपि च मायातः खलु कालशक्तिरखिला दृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विदधुः तस्या सहायक्रिया प्रादुर्भूय गुणान् विकास्य विदतुः तस्या सहायक्रियाम् एवञ्च द्विपरार्धकालविगता वीक्षांसि सृक्षात्मिकाम् बिभ्राणे त्वयि चुक्षुभे त्रिभुवनी भावाय माया स्वयं मायातः खलु कालशक्तिरखिला दृष्टं स्वभावोऽपि च प्रादुर्भूय गुणान् विकास्य विदधुः तस्या सहायक्रिया माया सन्निहितो प्रविष्टवपुषा माया सन्निहितो प्रविष्टवपुषा साक्षीति गीतो भवान् साक्षीति गीतो भवान् माया सन्निहितो प्रविष्टवपुषा माया सन्निहितो प्रविष्टवपुषा साक्षीति गीतो भवान् साक्षीति गीतो भवान् भेदैस्तां प्रतिबिम्बतो विविशिवान् वेदैस्तां प्रतिबिम्बितो विविशिवान् जीवोऽपि नैवापरः
जीवोऽपि नैवापरः भेदैस्तां प्रतिबिम्बतो विविशिवान् वेदैस्तां प्रतिबिम्बतो विविशवान् जीवोऽपि नैवापरः जीवोऽपि नैवापरः कालादिप्रतिबोधिताथ भवता कालादिप्रतिबोधितात भवता संचोदिता च स्वयम् सञ्चोदिता च स्वयम् कालादिप्रतिबोधिताथ भवता कालादिप्रतिबोधितात भवता संचोदिता च स्वयम् सञ्चोदिता च स्वयम् माया स खलु बुद्धितत्त्वमसृजत् माया स खलु बुद्धितत्त्वमसृजत् योऽसौ महानुच्यते योऽसौ महानुच्यते माया स खलु बुद्धितत्त्वमसृजत् माया स खलु बुद्धितत्त्वमसृजत् योऽसौ महानुच्यते योऽसौ महानुच्यते माया सन्निहितो प्रविष्टवपुषा साक्षीति गीतो भवान् माया सन्निहितो प्रविष्ट वपुषा साक्षीदिगीतो भवान् भेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः वेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः कालादिप्रतिबोधितात भवता संचोदिता च स्वयम् कालादिप्रतिबोधितात भवता सञ्चोदिता च स्वयम् माया स खलु बुद्धितत्त्वमसृजत् योऽसौ महानुच्यते माया स खलु बुद्धितत्त्वमसृजत् योऽसौ महानुच्यते माया सन्निहितो प्रविष्टवपुषा साक्षीति गीतो भवान् भेदैस्तां प्रतिबिम्बतो विविशिवान् जीवोऽपि नैवापरः कालादिप्रतिबोधिताथ भवता संचोदिता च स्वयम् माया स खलु बुद्धितत्त्वमसृजत् योऽसौ महानुच्यते तत्रासौ त्रिगुणात्मकोऽपि च महान् तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानस्वयम् सत्त्वप्रधानस्वयम् तत्रासौ त्रिगुणात्मकोऽपि च महान् तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानस्वयम् सत्त्वप्रधानस्वयम् जीवेऽस्मिन् खलु निर्विकल्पमहमित् जीवेऽस्मिन् खलु निर्विकल्पमहमित् युद्बोधनिष्पादकः उद्बोधनिष्पादकः जीवेऽस्मिन् खलु निर्विकल्पमहमित् जीवेऽस्मिन् खलु निर्विकल्पमहमित् युद्बोधनिष्पादकः युद्बोधनिष्पादकः चक्रेऽस्मिन् सविकल्पबोधकमहन्
चक्रेऽस्मिन् सविकल्पबोधः महन् तत्त्वं महान् खल्वसो तत्त्वं महान् कल्वसौ चक्रेऽस्मिन् सविकल्पबोधकमहन् चक्रेऽस्मिन् बोधक महन् तत्त्वं महान् खल्वसो तत्त्वं महान् कल्वसौ सम्पुष्टं त्रिगुणैस्तमोतिबहुलम् सम्पुष्टं त्रिगुणैस्तमोदिबहुलम् विष्णो भवत्प्रेरणात् विष्णो भवत्प्रेरणात् सम्पुष्टं त्रिगुणैस्तमोतिबहुलम् सम्पुष्टं त्रिगुणैस्तमोदिबहुलम् विष्णो भवत्प्रेरणात् विष्णो भवत्प्रेरणात् तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानस्वयम् तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानस्वयम् जीवेऽस्मिन् खलु निर्विकल्पमहमेत् युद्बोधनिष्पादकः जीवेऽस्मिन् खलु निर्विकल्पमहमेत् युद्बोधनिष्पातकः चक्रेऽस्मिन् सविकल्पबोधकमहन् तत्त्वं महान् खल्वसो चक्रेऽस्मिन् सविकल्पबोधः महन् तत्त्वं महान् कल्वसौ सम्पुष्टं त्रिगुणैस्तमोतिबहुलम् विष्णो भवत्प्रेरणात् सम्पुष्टं त्रिगुणैस्तमोदिबहुलं विष्णो भवत्प्रेरणात् तत्रासौ त्रिगुणात्मकोऽपि च महान् सत्त्वप्रधानस्वयम् जीवेऽस्मिन् खलु निर्विकल्पमहमेत् युद्बोधनिष्पादकः चक्रेऽस्मिन् सविकल्पबोधकमहन् तत्त्वं महान् खल्वसो सम्पुष्टं त्रिगुणैस्तमोतिबहुलम् विष्णो भवत्प्रेरणात् सोऽहं च त्रिगुणक्रमात्रिविधताम् सोऽहं च त्रिगुणं क्रमात् त्रिविधताम् आसाद्य वैकारिको आसाद्य वैकारिको सोऽहं च त्रिगुणक्रमात्रिविधताम् सोऽहं च त्रिगुणक्रमात् त्रिविधताम् आसाद्य वैकारिको आसाद्य वैकारिको भूयस्तैजसतामसाविति भवन् भूयस्तैजसतामसा विधिभवन् आद्येन सत्त्वात्मना आद्येन सत्त्वात्मना भूयस्तैजसतामसाविति भवन् भूयस्तैजसतामसा विधिभवान् आद्येन सत्त्वात्मना आद्येन सत्त्वात्मना देवानिन्द्रियजनिनो कृतदिशा देवानिन्द्रियमानिनो कृतदिशा वातार्कपाश्यश्विनो वातार्कपाश्यस्विनो देवानिन्द्रियमानिनो कृतदिशा
देवानिन्द्रियमानिनो कृतदिशा वातार्कपाश्यश्विनो वातार्कपाश्यस्विनो वह्नीन्द्राच्युतमित्रकान् विधुविधि मन्नीन्द्राच्युतमित्रकान् विदुविति श्रीरुद्रशारीरकान् श्रीरुद्रशारीरकान् वह्नीन्द्राच्युतमित्रकान् विधुविधि वह्नीन्द्राच्युतमित्रकान् विदुविति श्रीरुद्रशारीरकान् श्रीरुद्रशारीरकान् सोऽहं च त्रिगुणक्रमात्रिविधताम् आसाद्य वैकारिको सोऽहं च त्रिगुणक्रमात्रिविधताम् आसाद्य वैकारिको भूयस्तैजसतामसाविति भवन् आद्येन सत्त्वात्मना भूयस्तैजस तामसा विधि भवन् आद्येन सत्त्वात्मना देवानिन्द्रियमानिनो कृतदिशा वातार्कपाश्यश्विनो देवानिन्द्रियमानिनो कृतदिशा वातार्कभाष्यस्विनो वह्नीन्द्राच्युतमित्रकान् विधुविधि श्रीरुद्रशारीरकान् वह्नीन्द्राच्युतमित्रकान् विदुविति श्रीरुद्रशारीरकान् सोऽहं च त्रिगुणक्रमात्रिविधताम् आसाद्य वैकारिको भूयस्तैजसतामसाविति भवन् आद्येन सत्त्वात्मना देवानिन्द्रियमानिनो कृतदिशा वातार्कपाश्यश्विनो वह्नीन्द्राच्युतमित्रकान् विधुविधि श्रीरुद्रशारीरकान् भूमन्मानसबुद्ध्यहङ्कृतिमिल भूमन्मानसपुत्यहं कृतिमिलच् चित्ताख्यवृत्त्यन्वितम् चित्ताख्यवृत्त्यन्वितम् भूमन्मानसबुद्ध्यहङ्कृतिमिल भूमन्मानसबुद्ध्यहं कृतिमिलच् चित्ताख्यवृत्त्यन्वितम् चित्ताख्यवृत्त्यन्वितम् तच्चान्तःकरणं विभो तव बलात् तच्चान्तःकरणं विभो तव बलात् सत्त्वांश एवासृजत् सत्त्वांश एवांसृजत् तच्चान्तःकरणं विभो तव बलात् तच्चान्तःकरणं विभो तव बलात् सत्त्वांश एवासृजत् सत्त्वांश एवासृजत् जातस्तैजसतो दशेन्द्रियगणः जातस्तैजसदो दशेन्द्रियगणः तत्तामसांशात् पुनः तत्तामसां चात् पुनः जातस्तैजसतो दशेन्द्रियगणः जातस्तैजसदो दशेन्द्रियगणः तत्तामसांशात् पुनः तत्तामसां चात् पुनः
तन्मात्रं नभसो मरुत्पुरपते तन्मात्रं नभसो मरुत्पुरपते शब्दो जनित्वद्बलात् शब्दो जनी त्वद्बलात् तन्मात्रं नभसो मरुत्पुरपते तन्मात्रं नभसो मरुत्पुरपते शब्दो जनित्वद्बलात् तप्तो जनी त्वद्बलात् भूमन्मानसबुद्ध्यहङ्कृतिमिलच्चित्ताख्यवृत्त्यन्वितम् भूमन्मानसपुत्यहं कृतिमिलच् चित्ताख्यवृत्त्यन्वितम् तच्चान्तःकरणं विभो तव बलात् सत्त्वांश एवासृजत् तच्चान्तःकरणं विभो तव बलात् सत्त्वांश एवासृजत् जातस्तैजसतो दशेन्द्रियगणः तत्तामसांशात् पुनः जातस्तैजसतो दशेन्द्रियगणः तत्तामसां चात् पुनः तन्मात्रं नभसो मरुत्पुरपते शब्दो जनित्वद्बलात् तन्मात्रं नभसो मरुत्पुरपते सप्तो जनी त्वद्बलात् भूमन्मानसबुद्ध्यहङ्कृतिमिलच्चित्ताख्यवृत्त्यन्वितम् तच्चान्तःकरणं विभो तव बलात् सत्त्वांश एवासृजत् जातस्तैजसतो दशेन्द्रियगणः तत्तामसांशात् पुनः तन्मात्रं नभसो मरुत्पुरपते शब्दो जनित्वद्बलात् शब्दात् व्योमततः ससर्जित विभो सप्तात् व्योमततः ससर्जित विभो स्पर्शं ततो मारुतम् स्पर्शं ततो मारुतम् शब्दात् व्योमततः ससर्जित विभो सप्तात् व्योमततः ससर्जित विभो स्पर्शं ततो मारुतम् स्पर्शं ततो मारुतम् तस्माद्रूपमतो महोतचरसम् तस्मात् रूपमतो महोदचरसम् तोयं च गन्धं महीम् तोयं च गन्धं महीम् तस्माद्रूपमतो महोतचरसम् तस्मात् रूपमदो महोदचरसम् तोयं च गन्धं महीम् तोयं च गन्धं महीम् एवं माधव पूर्वपूर्वकलनात् एवं माधव पूर्वपूर्वकलनात् आद्याद्यधर्मान्वितम् आद्यात्यधर्मान्वितम् एवं माधव पूर्वपूर्वकलनात् एवं माधव पूर्वपूर्वकलनात् आद्याद्यधर्मान्वितम् आद्यात्यधर्मन्वितम् भूतग्राममिमं त्वमेव भगवन् भूतग्राममिमं त्वमेव भगवन् प्राकाशयस्तामसात्
प्राकाशयस्तामसात् भूतग्राममिमं त्वमेव भगवन् भूतग्राममिमं त्वमेव भगवन् प्राकाशयस्तामसात् प्राकाशयस्तामसात् शब्दाद्व्योमततः ससर्जित विभो स्पर्शं ततो मारुतम् सप्ताद्व्योमततः ससर्जित विभो स्पर्शं ततो मारुतम् तस्माद्रूपमतो महोऽथ च रसम् तोयं च गन्धं महीम् तस्मात् रूपमदो महोद च रसं तोयं च गन्धं महीम् एवं माधव पूर्वपूर्वकलनात् आद्याद्य धर्मान्वितम् एवं माधव पूर्वपूर्वकलनात् आद्याद्य धर्मान्वितम् भूतग्राममिमं त्वमेव भगवन् प्राकाशयस्तामसात् भूतग्राममिमं त्वमेव भगवन् प्रागाशयस्तामसात् शब्दाद्व्योमततः ससर्जित विभो स्पर्शं ततो मारुतम् तस्माद्रूपमतो महोऽथ च रसम् तोयं च गन्धं महीम् एवं माधव पूर्वपूर्वकलनात् आद्याद्य धर्मान्वितम् भूतग्राममिमं त्वमेव भगवन् प्राकाशयस्तामसात् एते भूतगणास्ततेन्द्रियगणा एते भूतगणास्ततेन्द्रियगणा देवाश्च जाताः पृथक् देवाश्च जाता पृथक् एते भूतगणास्तथेन्द्रियगणा एते भूतगणास्ततेन्द्रियगणा देवाश्च जाताः पृथक् देवाश्च जाता पृथक् नो शेकुर्भुवनाण्डनिर्मितविधौ नो शेकुर्भुवनाण्डनिर्मितविधौ देवैरमीभिस्तदा देवैरमीभिस्तथा नो शेकुर्भुवनाण्डनिर्मितविधौ नो शेकुर्भुवनाण्डनिर्मितविधौ देवैरमीभिस्तदा देवैरमीभिस्तथा त्वं नानाविधसूक्तिः नुतगुणः त्वं नानाविधसूक्तिः नुतगुणः तत्त्वान्यमून्या विशम् तत्त्वान्यमून्या विषम् त्वं नानाविधसूक्तिः नुतगुणः त्वं नानाविध शुक्तिभिर्नुतगुणः तत्त्वान्यमून्या विशम् तत्त्वान्यमून्या विशन् चेष्टाशक्तिमुदीर्यतानि घटयन् चेष्टाशक्तिमुदीर्यतानि कटयन् हैरण्यमण्डं व्यधाः हैरण्यमण्डं व्यताः
चेष्टाशक्तिमुदीर्यतानि घटयन् चेष्टाशक्तिमुदीर्य तानि कटयन् हैरण्यमण्डं व्यधाः हैरण्यमण्डं व्यताः एते भूतगणास्ततेन्द्रियगणा देवाश्च जाता पृथक् एते भूतगणास्ततेन्द्रियगणा देवाश्च जाता पृथक् नोषे कुर्भुवनाण्डनिर्मितविधौ देवैरमीभिस्तदा नोषे कुर्भुवनाण्ड निर्मितविधौ देवैरमीभिस्तथा त्वं नानाविधसूक्तिहीनुतगुणः तत्त्वान्यमून्या विशम् त्वं नानाविधशुक्तिभिर्नुतगुणः तत्त्वान्यमून्या विशन् चेष्टाशक्तिमुदीर्यतानि घटयन् हैरण्यमण्डं व्यधाः चेष्टाशक्तिमुदीर्यतानि कटयन् हैरण्यमण्डं व्यता एते भूतगणास्तथेन्द्रियगणा देवाश्च जाताः पृथक् नोषे कोर्भुवनाण्डनिर्मितविधौ देवैरमीभिस्तदा त्वं नानाविधसूक्तिहीनुतगुणः तत्त्वान्यमून्या विशम् चेष्टाशक्तिमुदीर्यतानि घटयन् हैरण्यमण्डं व्यधाः अण्डं तत् खलु पूर्वसृष्टसलिले अण्डं तत् खलु सृष्टसलिले तिष्ठत्सहस्रं समाः दृष्टत्सहस्रं समाः अण्डं तत् खलु पूर्वसृष्टसलिले अण्डं तत् खलु पूर्वसृष्टसलिले तिष्ठत्सहस्रं समाः दृष्टत्सहस्रं समाः निर्भिन्दन्न कृताश्चतुर्दश जगत् निर्बिन्दन्न कृता चतुर्दश जगत् रूपं विराडाह्वयम् रूपं विराडाह्वयम् निर्भिन्दन्न कृताश्चतुर्दश जगत् निर्बिन्दन्न कृता चतुर्दश जगत् रूपं विराडाह्वयम् रूपं विराडाह्वयम् साहस्रैः करपादमूर्धनिवहैर् साहस्रैर्करपादमूर्तनिवहै निःशेषजीवात्मको निःशेषजीवात्मको साहस्रैः करपादमूर्धनिवहैर् साहस्रैर्करपादमूर्तनिवहै निःशेषजीवात्मको निःशेषजीवात्मको निर्भातोऽसि मरुत्पुराधिपसमाम् निर्पादोऽसि मरुत्पुराधिपसमाम् त्रायस्व सर्वामयात् त्रायस्व सर्वामयात् निर्भातोऽसि मरुत्पुराधिपसमाम्
निर्पादोऽसि मरुत्पुराधिपसमाम् त्रायस्व सर्वामयात् त्रायस्व सर्वामयात् अण्डं तत्खलु पूर्वसृष्टसलिले तिष्ठत्सहस्रं समाः अण्डं त्वत्खलु पूर्वसृष्टसलिले दृष्टत्सहस्रं समाः निर्भिन्दन्न कृताश्चतुर्दश जगत् रूपं विराडाह्वयम् निर्बिन्दन्न कृता चतुर्दश जगत् रूपं विराडाह्वयम् साहस्रैः करपादमूर्धनिवहैर्निःशेषजीवात्मको साहस्रैर्करपादमूर्तनिवहैर्निःशेषजीवात्मको निर्भातोऽसि मरुत्पुराधिपसमां त्रायस्व सर्वामयात् निर्पादोऽसि मरुत्पुराधिपसमां त्रायस्व सर्वमयात् अण्डं तत्खलु पूर्वसृष्टसलिले तिष्ठत्सहस्रं समाः निर्भिन्दन्न कृताश्चतुर्दश जगत् रूपं विराडाह्वयम् साहस्रैः करपादमूर्धनिवहैर्निःशेषजीवात्मको निर्भातोऽसि मरुत्पुराधिपसमां त्रायस्व सर्वामयात् सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द श्रीगुरुवायूरप्पा चरणं नारायण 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 नारायण